जगन्नाथ सुदर्शन दारु ब्रह्म स्वरूपाय चतुर्धामूर्तये स्वाहा चतुर्धामूर्तये स्वाहा चतुर्धामूर्तये स्वाहा वरदानाय स्वाहा भाईस्वादाय स्वाहा नीलचक्राय स्वाहा पतितवामनाय स्वाहा वरुणकुमाय स्वाहा गरुडकुमाय स्वाहा नमो भगवते वासुदेवाय श्री चतुर्धामूर्तये स्वाहा। ओम नमस्ते तावता भूदेवता ओम आपदामुपहत्तारो धारता सर्वसम्पदा लोकाभिराम श्रीराम हनुमान उग्रवीर महाविष्णु धर्म सुबुधमुख नृसिंह भद्र स्वागम नारायणाय ओम कृष्णाय वासुदेवाय देवकीनंदनाय च नन्दगोपकुमाराय स्वाहा कृष्णाय नमो भगवते वासुदेवाय स्वाहा। ओम नमस्ते तावता देवता गणपत्यादि देवता नमो सत्यनारायण स्वाहा अनंतनारायण स्वाहा रविनारायण स्वाहा। ओम नमस्ते श्री गोपीनाथाय स्वाहा गोपालाय स्वाहा साख्योपालाय स्वाहा निर्माधवाय दुरामाय स्वाहा ओम विहारी स्वाहा राधामाधवाय स्वाहा नमो भगवते वासुदेवाय स्वाहा। ओम श्री असदय लक्ष्मी समुदया ओरात्रे रत्नकेत्राणि रूपमय संजान श्री श्री सार सार सर्व आहार स्वाहा पापकाना सरस्वती वाजी विवाद विवती मभिहस्तु सदा सरस्वती स्वाहा भूर्भुवस्पतस्सवितृवरेण्यं भृगुदेवश्रीमेदुहिनुष्टानि उपदानं हितस्य सावित्री विधमाता ब्रह्मा स्वादं सावित्री दिव्ये। ओम नमस्ते आब्रह्मण ब्रह्म वर्चस्य ब्रह्माय स्वाहा। ओम अष्टादशमातृगुणभ्यो स्वाहा षोडशमातृगुणभ्यो स्वाहा। ओम ऐं ऐं चण्डा चण्डीदिभ्ये स्वाहा। ओम वासुस्पदे प्रत्यन्न सर्वाधिपदे चतुष्पदे स्वाहा वास्तुपुरुषाब्रह्मणे। ओम अहं हनुमते रुद्रात्मैमाविभमने स्वाहा शङ्कर्तीश्वराय स्वाहा विश्वकर्माय स्वाहा। ओम नमस्ते ओम नमस्ते तावता भूदेवता गणपत्यादि देवता निर्बन्धः सन्तोषं कुरु भव जगवानस्य कुरु भव। मला पेपरचं गुगलचं देवता। ओम पूर्णदर्भे परात्पर पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते स्वाहा पूर्णस्य पूर्णकामाय। ओम नमस्ते तावता भूदेवता त्र्यम्बकं यजामहे सुगन्धे पुष्टिवर्धनाः कृपारूपिणं शिवाय स्वाहा सप्तेश्वराय नमः शिवाय घाटेश्वराय स्वाहा ब्राह्मणाय स्वाहा राजराजेश्वराय स्वाहा माणिकेश्वराय स्वाहा घाटेश्वराय स्वाहा नमः शिवाय महारुद्राय वाणेश्वराय स्वाहा।